भुवनेश्वरं सर्वदेवात्मको केशः तेजस्वी रश्मिभावनः येष देवासुरगणान् लोकान् पादिगभस्तिभिः येष ब्रह्मा च विष्णुश्च शिवस्कन्दप्रजापतिः मगेन्द्रो तनतकालो यमश्रोमो ज्ञपाम्बतिः पितरो वचवसाद्या केष्मिनो मरुतो मनो वायुर्वह्निः प्रजा प्राणः ऋतुगत्ता प्रभाकरः आदित्य सविता सूर्यः गः पूषा कभस्तिमान् स्वर्णचतुर्शोभानुः हिरण्यरेतो दिवाकरः हरितत्वत्सहस्राक्षि सप्तसप्तैर्मरीषीमान् तिमिरोन्मदनश्चम्बुः त्वष्टा माता आदित्याय सोमाय मंगलाय बुधाय च गुरुशुक्रशनिभ्यश्च राघवे केतवे नमो नमः। ओम सूर्याय नमः।